रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मी सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावन वने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च
विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी
वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेद न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दयात्वं निद्रात्वं तृष्णात्वं बुद्धिरूपिणी
कीर्तिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेद न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ
सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दयात्वं निद्रात्वं तृष्णात्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धात्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जात्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावन वने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेज
तेजः स्वरूपा च प्रभारूपा च सन्ततम् गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दयात्वं निद्रात्वं तृष्णात्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धात्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जात्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपेण
रूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावन वने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा
देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावन वने वने
विलासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणानामधिदेवी त्वं
कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले
नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च
सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात्
त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावन वने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्द
स्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी
विनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः
किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयी विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं सकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मा परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वशस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्री देवी त्वं ब्रह्मणश्च सरस्वती प्राणनामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठिता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गादिदेवी त्वं नामन चेत्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदंशां शकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवि त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टा चाङ्कुररूपिणी वह्नौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्यतेजः स्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्गे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी शुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन
सहस्रवक्त्रस्त्वां स्तोतुं न च शक्तः सुरेश्वरी वेदा न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये